ఇరు ఒన్వదావ్ దశకం మోహిని అవతర ఉద్గచ్చత స్వ కరామృతం హరత్స శరణాన్ అనునీయ దేవాన్ సోదీతదేవత్ ప్రభావా ఉద్యవయూత్య కలహద్దితిజా బూవూ శ్యామాృచా పి వయసాపి తీం ప్రాప్ొసిచమండల భురాం पीयूषकुंभकलहम पुच्य सर्वे तृष्णाकुला प्रत्युस्व दुर्जकुंबे काभजस्व सुधाइमा मीति आरूढ़गव विवशा अभियाचो मौन विश्वते मयि कथम कुलता दैत्याह इलपन्नपिश्वसीतान अता नहीं मोदुदा कलशम येषु दधसु सां दुश्चेम मम्मी सह इति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशित देवदयिता लीलाविलासगतिभिः समदा सुधां ताम् अस्मा स्वीयं प्रणयिनि इत्यसुरेषु तेषु जोषं स्थितेश्वत समाप्य सुदां सुरेषु त्वं भक्तलोकवसगो निजरूपमेत्य सर्वानुमर्थपरिपीत अर्थपरिपीतसुदं व्यलावीः त्वत्तः सुदाहरणयोग्यफलं దత్వాగతే త్వఈ సురే కలుతే వ్యగృష్న్ గోరేతమూ చతిరనే బలి దయత్యమాయా व्यामोहिते सुरगणे त्वमिह आविरासीः त्वं अतमालि मुकान जगन्त शक्रो जगान जगानबलिजम्बलान् शपाकान् शुष्कार्द्रदुष्करवदे नमुचौचलूने फेने न नारदगिरा नरुणोरणं त्वम् योषा वपुर्धनुज मोहन आहितं ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदं ते स्तुत्वा ब्रवीद् अभिमतं त्वमतो तिरोदाः आराम सीमनि च कन्दुक गातलीला लोलायमाननयनां कमनीं मनोज्ञाम् वामेव वीक्ष विगलद्वसनामनो भूवेगादनङ्गरिपु अङ्गसमालिलिङ्ग भूयोऽपि विधृतवती उपदाव्य देवो वीर्यप्रमोक्षविकसत्परमार्तबोधः त्वन्मानि तत्तव महत्त्वम् उवाच देव्यै तत्तादृशस्त्वम् अवगातनिकेतनात् சுவாமியே சரணமையப்பா குருவாயூரப்பா சரணம் சர்வத்திர கோவிந்த நாம சங்கீர்த்தனம் கோவிந்தா கோவிந்தா இந்த மோகினி அவதாரம் தசகத்துல சிவபெருமானும் மகாவிஷ்ணும் ஒன்று கூடும்போது தோன்றிய பகவான் தான் ஸ்ரீ ஐயப்பன் ஆகினால இந்த தசகம் முடியும் போது சுவாமியே சரணம் ஐயப்பா அப்படிங்கிற நாமத்தை ஒரு நாம் சொல்லணும்